ॐ श्री आदित्य कवचम् विनियोगः। ॐ अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणिरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्याधिभिर्वृतम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयम् पातु भानुमान् मध्यम् च पातु सप्तास्वो नाभिम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलम् पातु तिस्साम्पतिः पादौ वृद्धः सदा पातु मित्रोऽपि सकलम् वपुः वेदत्रयात्मकम् स्वामिन् नारायण जगत्पते अयातयामम् तम् कञ्चिद्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिवृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तम् दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमम् भुवि कृताञ्जलिपुटो भूत्वा सूर्यसाग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितम् पूर्वम् यातयाम विवर्जितम् सत्त्वप्रधानम् शुक्लाख्यम् वेदरूपमनामयम् शब्दब्रह्ममयम् वेदम् सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमम् सविता स्वयम् तेन प्रथमदत्तेन वेदेन परमेश्वर याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिशकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदम् प्रोक्तम् महापुण्यम् पवित्रम् पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ॐ श्री आदित्य कवचम् विनियोगः। ॐ अस्य श्रीमदादित्य कवच स्तोत्र महामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप जगदीच्छन्दसि घृणिरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्याधिभिर्वृतम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम्
ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयम् पातु भानुमान् मध्यम् च पातु सप्तास्वो नाभिम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलम् पातु तिस्साम्पतिः पादौ वृद्धः सदा पातु मित्रोऽपि सकलम् वपुः वेदत्रयात्मकम् स्वामिन् नारायण जगत्पते अयातयामम् तम् कञ्चिद्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिवृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तम् दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमम् भुवि कृताञ्जलिपुटो भूत्वा सूर्यः साग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितम् पूर्वम् यातयामविवर्जितम् सत्त्वप्रधानम् शुक्लाख्यम् वेदरूपमनामयम् शब्दब्रह्ममयम् वेदम् सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमम् सविता स्वयम् तेन प्रथमदत्तेन वेदेन परमेश्वर याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिशकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदम् प्रोक्तम् महापुण्यम् पवित्रम् पापनाशनम् यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् ॐ श्री आदित्यकवचम् विनियोगः ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदीच्छन्दसि घृणिरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्याधिभिर्वृतम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयम् पातु भानुमान् मध्यम् च पातु सप्तास्वो नाभिम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः
जङ्घे पातु च मार्ताण्डो गलं पातु त्विस्साम्पतिः पादौ वृद्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकं स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चिद्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिवृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमं भुवि कृताञ्जलिपुटो भूत्वा सूर्यः साग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितम् सत्त्वप्रधानं शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वर याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिशकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात् ॐ श्री आदित्यकवचम् विनियोगः ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदीच्छन्दसि घृणिरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्याधिभिर्वृतम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयम् पातु भानुमान् मध्यम् च पातु सप्तास्वो नाभिम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलम् पातु त्विस्साम्पतिः पादौ वृद्धः सदा पातु मित्रोऽपि सकलं वपुः वेदत्रयात्मकं स्वामिन् नारायण जगत्पते अयातयामं तं कञ्चिद्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिवृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तं दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमं भुवि कृताञ्जलिपुटो भूत्वा सूर्यः साग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितं पूर्वं यातयामविवर्जितम् सत्त्वप्रधानं
शुक्लाख्यं वेदरूपमनामयम् शब्दब्रह्ममयं वेदं सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमं सविता स्वयं तेन प्रथमदत्तेन वेदेन परमेश्वर याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिशकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्। ॐ श्री आदित्यकवचम् विनियोगः। ॐ अस्य श्रीमदादित्यकवचस्तोत्रमहामन्त्रस्य याज्ञवल्क्यो महर्षिः अनुष्टुप् जगदिच्छन्दसि घृणिरिति बीजम् सूर्य इति शक्तिः आदित्य इति कीलकम् श्रीसूर्यनारायण प्रीत्यर्थे जपे विनियोगः। ध्यानम् उदयाचलमागत्य वेदरूपमनामयम् तुष्टावपरया भक्त्या वालखिल्याधिभिर्वृतम् देवासुरैः सदा वन्द्यम् ग्रहैश्च परिवेष्टितम् ध्यायन् स्तुवन् पठन् नाम यः सूर्यकवचम् सदा घृणिः पातु शिरोदेशम् सूर्यः फालम् च पातु मे आदित्यो लोचने पातु श्रुति पातु प्रभाकरः घ्राणम् पातु सदा भानुः अर्कः पातु मुखम् तथा जिह्वाम् पातु जगन्नाथः कण्ठम् पातु विभावशुः स्कन्धौ गृहपतिः पातु भुजौ पातु प्रभाकरः अहस्करः पातु हस्तौ हृदयम् पातु भानुमान् मध्यम् च पातु सप्तास्वो नाभिम् पातु नभोमणिः द्वादशात्मा कटिम् पातु सविता पातु सृक्किणी उरु पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे पातु च मार्ताण्डो गलम् पातु तिस्साम्पतिः पादौ वृद्धः सदा पातु मित्रोऽपि सकलम् वपुः वेदत्रयात्मकम् स्वामिन् नारायण जगत्पते अयातयामम् तम् कञ्चिद्वेदरूपः प्रभाकरः स्तोत्रेणानेन सन्तुष्टो वालखिल्यादिभिवृतः साक्षाद्वेदमयो देवो रथारूढः समागतः तम् दृष्ट्वा सहसोत्थाय दण्डवत् प्रणमम् भुवि कृताञ्जलिपुटो भूत्वा सूर्यसाग्रे स्थितस्तदा वेदमूर्तिर्महाभागो ज्ञानदृष्टिर्विचार्य च ब्रह्मणा स्थापितम् पूर्वम् यातयामविवर्जितम् सत्त्वप्रधानम् शुक्लाख्यम् वेदरूपमनामयम् शब्दब्रह्ममयम् वेदम् सत्कर्म ब्रह्मवाचकम् मुनिमध्यापयामास प्रथमम् सविता स्वयम् तेन प्रथमदत्तेन वेदेन परमेश्वर याज्ञवल्क्यो मुनिश्रेष्ठः कृतकृत्यो भवत्तदा ऋगादिशकलान् वेदान् ज्ञातवान् सूर्यसन्निधौ इदं प्रोक्तं महापुण्यं पवित्रं पापनाशनं यः पठेत् शृणुयाद्वापि सर्वपापैः प्रमुच्यते वेदार्थज्ञानसम्पन्नः सूर्यलोकमवाप्नुयात्।